Hare Krishna. We are learning Srimad Bhagavatam important verses. Today we will learn from 1.8.41 onwards. Let us start. Repeat after me. Atha क्या देख रहे हैं? अथ Vishwa Isha विश्व ईश Vishwa Atman विश्व आत्मन Vishwamurte विश्वमूर्ते Svakeshu Me स्वकेषु मे Sneha Pasham स्नेह स्नेहपाशम् Imam इमं Chindhi छिन्दि Dridham दृढं Pandushu पाण्डुषु Vrishnishu वृष्णिषु Atha Vishvesha Vishwatman अथ विश्वेश विश्वात्मन् Vishwamurte Swakeshu Me विश्वमूर्ते स्वकेषु मे Snehapasham Imam Chindhi स्नेहपाशम् इमं छिन्दि Dridham Pandushu Vrishnishu दृढं पाण्डुषु वृष्णिषु अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्धि दृढं पाण्डुषु वृष्णिषु स्नेहपाशम् इमं छिन्दि दृढं दृढं पाण्डुषु वृष्णिषु अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्धि दृढं पाण्डुषु वृष्णिषु अथ अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्दि दृढं पाण्डुषु वृष्णिषु O Lord of the universe, soul of the universe, O personality of the form of the universe, please therefore sever my tie of affection for my kinsmen, the Pandavas and the Vrishnis. अथ विश्वेश विश्वात्मन् अथ अथ विश्वेश विश्वात्मन् अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे विश्वमूर्ते स्वकेषु मे विश्वमूर्ते स्वकेषु मे विश्वमूर्ते स्वकेषु मे स्नेहपाशम् इमं छिन्धि स्नेहपाशम् इमं छिन्दि स्नेहपाशम् इमं छिन्धि स्नेहपाशम् इमं छिन्दि दृढं पाण्डुषु वृष्णिषु दृढं पाण्डुषु पाण्डुषु वृष्णिषु दृढं पाण्डुषु वृष्णिषु दृढं पाण्डुषु वृष्णिषु अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे। अथ विश्वेषु विश्वात्मन् स्वकेषु मे। अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे। यत् अथ विश्वेषु विश्वात्मन् स्वकेषु मे। स्नेहपाशम् इमं छिन्दि दृढं पाण्डुषु वृष्णिषु। स्नेहपाशं छिन्दि वृष्णिषु। स्नेहपाशम् इमं छिन्दि दृढं पाण्डुषु वृष्णिषु। स्नेहपाशम् इमं छिन्दि दृढं पाण्डुषु वृष्णिषु। अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे। स्नेहपाशम् इमं छिन्दि दृढं पाण्डुषु वृष्णिषु। अथ अथ विश्वेश विश्वमूर्ते स्वकेषु मे। स्नेहपाशम् इमं छिन्दि दृढं पाण्डुषु वृष्णिषु। अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे। स्नेहपाशम् इमं छिन्दि दृढं पाण्डुषु वृष्णिषु। अथ विश्वेश विश्वात्मन् विश्वमूर्ते केषु मे। स्नेहपाशं छिन्दि पाण्डुषु वृष्णिषु। Verse number 42. Tvayi me may ananya vishaya अनन्यविषया matihi madhupate मधुपते asakrit असत्कृत asakrit असत्कृत ratim रतिं udvahatat उद्वहताद् अद्धा अद्धा गंगा गंगा इव इव ओघम ओघम् उदन्वती। उदन्वती। त्वयि मेनन्य विषया त्वयि मेनन्यविषया मतिर्मधुपते सकृत् मधुपते सकृत् रतिम् उद्वहताद् अद्धा गंगे वौघम् उदन्वती। गंगे गंगे उदन्वती। त्वयि मेनन्य विषया मतिर्मधुपते सकृत् त्वयि विषया मतिर्मधुपते सकृत् रतिम् उद्वहताद् अद्धा गंगे वौघम् उदन्वती। रथिं त्वयि मेनन्य विषया मतिर्मधुपते सकृत् रतिम् उद्वहताद् अद्धा गंगे वौघम् उदन्वती। त्वयि मे नन्यविषया नन्यविषया दुर्मते रथिं रतिम् उद्रहसा गङ्गे गङ्गे भोगं भोगम् उदन्वती। O Lord of Madhu, as the Ganges forever flows to the sea without hindrance, let my attention be constantly drawn unto you without being diverted to anyone else. त्वयि मेऽनन्यविषया त्वयि मेऽनन्यविषया त्वयि मेऽनन्यविषया त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् मतिर्मधुपते सकृत् मतिर्मधुपते सकृत् मतिर्मधुपते सकृत् रतिम् उद्वहताद् अद्धा रतिम् उद्वहताद् अद्धा रतिम् उद्वहतादद्धा रतिम् उद्वहताद् गङ्गे वौघम् उदन्वती गङ्गे गङ्गे उदन्वती उदन्वती गङ्गे वौघम् उदन्वती गङ्गे गङ्गे उदन्वती त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् त्वयि मेऽनन्यविषया मधुर्मधुपते सकृत् त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् रतिम् उद्वहतात् अद्धा गङ्गे वौघम् उदन्वती रतिम् उदहताद् रतिम् उद्वहतात् अद्धा गङ्गे वौघम् उदन्वती रथिं उदहताद् गङ्गे वोघम् उदन्वती त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् रतिम् उद्वहतात् अद्धा गङ्गे वौघम् उदन्वती त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् गङ्गे गङ्गे वोघम् उदन्वती। मेऽनन्यविषया मधुपते वौघम् उदन्वती त्वयि मेऽनन्यविषया मधुर्मधुपते सकृत् रतिं उदन्वती। Verse number 43. Shri Krishna Shri Krishna Krishna Sakha Krishna Sakha Vrishni Vrishni Rishabha. ऋषभ Avani Avani Dhrik Dhruk Rajanyavamsha Rajanyavamsha Dahana Dahana Anapavarga Anapavarga Virya Virya Govinda Govinda Go Go Dvija Dvija Sura Sura Artihara Artihara Avatara Avatara Yoga Ishvara Yoga Ishvara Akhila Akhila Guru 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 Bhagavan Bhagavan Namaha Te Namaste Shri Krishna Krishna Saga Krishna Saka Vrishnirishabha Vanidruk Shri Krishna Krishna Sakha Krishna Rishabha Yes. Avani Dhruk. Each line we will repeat twice. थोड़ा सा एक tough. Shri Krishna Krishna Sakha Vrishnirishabhavani Dhruk Shri Krishna Krishna Sakha Krishna Rishabha Bhavani Rishabh Graha. Dhruk Dhruk. Second part थोड़ा टफ है, वो रिपीट कर रहा हूँ. वृष्णिर्षभावनि दृक् Krishna Rishabh Avani Dhruk Shri Krishna Krishna Sakha वृष्ण्यऋषभावनि दृक् Shri Krishna Krishna Sakha Rishabhavani Dhruk Rajanya Vamsha दहनानपवर्ग Virya Rajanya Vansh Naan Virya Rajanya Vamsha दहनानपवर्ग Virya Rajanya Vansh Virya Govinda गोद्विज सुरारि सुरार्ति हरावतार गोविंद Govinda गोद्विज सुरार्ति हरावतार गोविंद गोविंद हरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। योगेश्वर योगेश्वराखिल नमस्ते नमस्ते योगेश्वराखिल गुरो भगवन् नमस्ते। नमस्ते। दो दो लाइन। श्री कृष्ण कृष्ण सख वृष्णि ऋषभावनि दृग् राजन्य वंश दहनानपवर्ग वीर्य। श्री कृष्ण कृष्ण ऋषभ राजन्य वंश राजन्य वंश दहनान अपवर्ग Virya. One more time. Shri Krishna Krishna सख वृष्ण्य ऋषभावनि दृग् राजन्य वंश दहनानपवर्ग वीर्य। श्री कृष्ण कृष्ण अजन्य वंश दहनान अपवर्ग वीर्य। गोविन्द गोद्विज सुरार्ति हरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। गोविंद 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 सुरावतार अखिल गुरु भगवन् नमस्ते। गोविन्द गोद्विज सुरार्ति हरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। गोविंद गोविंद हरावतार योगेश्वर अखिल गुरु भगवन् नमस्ते। पूरा श्लोक। श्री कृष्ण कृष्ण सख वृष्णि ऋषभावनि दृक् राजन्य वंश दहनानपवर्ग वीर्य गोविंद गोद्विज सुरार्ति हरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। श्री कृष्ण कृष्ण सखवृषभावनि राजन्य वंश अपवर्ग वीर्य भगवन् नमस्ते। भगवान नमस्ते। और एक बार बोलेंगे। श्री कृष्ण कृष्ण सख वृष्णि ऋषभावनि दृक् राजन्य वंश दहनानपवर्ग वीर्य गोविंद गोद्विज सुरार्ति हरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। श्री कृष्ण कृष्ण राजन्य वंश नमस्ते। भगवान नमस्ते। O Krishna, O friend of Arjuna, O chief amongst the descendants of Vrishni, you are the destroyer of those political parties which are disturbing elements on this earth. Your prowess never deteriorates. You are the proprietor of the transcendental abode, and you descend to relieve the distresses of the cows, the brahmanas, and the devotees. You possess all mystic powers, and you are the preceptor of the entire universe. You are the Almighty God, and I offer you my respectful obeisance. त्रिष्टुप छंदस में है यह श्लोक। श्री कृष्ण कृष्ण सख वृष्णि ऋषभावनि दृक् श्री कृष्ण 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 सख वृषभावनि दृक् श्री कृष्ण कृष्ण सख वृष्णि ऋषभावनि दृक् श्री कृष्ण वृषभावनि दृक् वीर्य राजन्यवंशदहनानपवर्गवीर्य। गोविन्द गोद्विजसुरार्तिहरावतार। गोविंद गोविन्द गोद्विजसुरार्तिहरावतार। गोविंद योगेश्वराखिल गुरो भगवन् नमस्ते। योगेश्वर अखिल गुरो नमस्ते। योगेश्वराखिल गुरो भगवन् नमस्ते। योगेश्वराखिल गुरो भगवन् नमस्ते। दो दो लाइन। श्री कृष्ण कृष्ण सख वृष्णि ऋषभावनीद्र राजन्य वंश दहनानपवर्गवीर्य। श्री कृष्ण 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 श्री कृष्ण कृष्ण सख वृष्णि ऋषभावनीद्र राजन्य वंश दहनानपवर्गवीर्य। श्री कृष्ण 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 वृषभ राजन्य वंश दहनान वीर्य। गोविंद गोद्विजसुरार्तिहरावतार। योगेश्वराखिल गुरो भगवन् नमस्ते। गोविंद नमस्ते। गोविंद गोद्विजसुरार्तिहरावतार। योगेश्वराखिल गुरो भगवन् नमस्ते। गोविंद नमस्ते। पूरा श्लोक। श्री कृष्ण कृष्ण सख वृष्णि ऋषभावनीद्र राजन्य वंश दहनानपवर्गवीर्य। गोविंद गोद्विजसुरार्तिहरावतार। योगेश्वराखिल गुरो भगवन् नमस्ते। श्री कृष्ण कृष्ण सख कृष्ण ऋषभ पावनी राजन्य वंश दहनान वर्ग वीर्य। गोविंद गोय द्विज सुरार्तिहरावतार। योगेश्वर अखिल गुरो भगवन् नमस्ते। भगवन् नमस्ते। One more time. Shri Krishna Krishna सख वृष्णि ऋषभावनीद्र राजन्य वंश दहनानपवर्गवीर्य। गोविंद गोद्विजसुरार्तिहरावतार। Hare Krishna. Hare Krishna. Hare Krishna. One more time I will sing. श्रीकृष्ण कृष्ण सकवृष्णिर्षभावनीदृक् राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। श्री कृष्ण कृष्ण सख राजन्य वंश दहनान वर्गवीर्य गोविंद गोय द्विज सुरार योगेश्वर नमस्ते। नमस्ते। आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा 41 to 43. Just listen, don't repeat. अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशम् इमं छिन्दी दृढं पाण्डुषु वृष्णिषु। त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् रतिम् उद्वहताद् अद्धा गंगे वौघम् उदन्वती। श्रीकृष्ण कृष्ण सकवृष्णिर्षभावनिदृक् राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। Repeat after me. Hare Krishna Hare Krishna Hare Krishna Hare Krishna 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 Hare Hare Krishna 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 Hare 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 Rama Hare Rama Hare Hare Rama Hare Rama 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 Hare Hare Rama Rama.